नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रं समुचितरीत्या नवसप्ततितम स्वतन्त्रतादिनम् अमानयत्। दिल्ली राजधान्यां चेङ्गोट्टा देशे देशीयपताकाम् उन्नीय भारतराष्ट्रं प्रति अभिसम्बोधनवेलायां प्रधानमन्त्री श्री नरेन्द्रमोदी नूतनपद्धतिः प्रख्यापयामास। 3 निमेषस्य स्वस्य भाषणे देशीयसुरक्षा, स्वयं पर्याप्तता, वित्ताभिवृद्धिविषयेषु च मुख्यप्राधान्यं सः अदात्। अक्टोबर् मासस्य अन्तिमवारात् प्रभृति नित्योपयोगवस्तूनां कृते मूल्यस्य ऊनत्वं सम्भवेत्। एतच्च केन्द्रसर्वकारस्य दीपावली सम्मानं भविष्यति च। अद्यतनवर्षस्य अन्तिममासे भारतराष्ट्रस्य प्रथम सेमीकण्डक्टर् चिप् विपण्याम् आगच्छेत्। 47-20सहस्रतमे वर्षे आणवोर्जशक्तिः 10 गुणितरूपेण संवर्धयेत्। आगामिनि परम्परायाः परिष्कारार्थं रिफॉर्म टैक्स फोर्स रूपवत् करिष्यति इति च स्वभाषणे प्रधानमन्त्री प्रख्यापयामास। स्वतन्त्रता दिनोत्सवम् अनुबन्ध्य राष्ट्रपति महोदय सैनिकपुरस्कारान् प्रख्यापयति स्म। 27,100 सैनिकाः धीरतापुरस्कारेषु 40 सैनिकाः विशिष्टसेवनपुरस्कारार्थं च निर्दिष्टाः सन्ति। येषु च 4 सैनिकेषु कीर्तिचक्राः, 15 सैनिकेषु वीरचक्राः, 16 सैनिकेषु शौर्यचक्राः च पुरस्कारार्थं योग्यताम् आगच्छन्ति। धन्यवादः।